भुजाकिशेः आमशङ्करछन्दहस्ते बिभर्षस्तवे शुभाङ्गरत्रताङ्गुरमाहिकं सेः पुरुषं जगतो शिवेर्वटसात्वागिरिशाच्छावदामसे यथा न सर्वं जगदेक्ष्मकं सुमनासदो अध्यभोजद्वक्ता प्रथमो देव्यभिषको अहेगुष्ठ सर्वाञ्जम्भयन् सर्वाञ्जयादधान्यः सव्यस्ताम्रो अरुणतोभृस्सुमङ्गलः ये चेमागं रुद्राभितो दिक्षुश्रुता सहस्रशोभेषाङ्हेड एव असय्यासृपतनीलग्रेभो विलोकितः उदयनं गोपा अदर्शनदर्शनदहार्यः उदयनं विश्वाभूतानि दृष्टो मृडयादनः नमस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अधोये सत्त्वानोहन्तेभ्यो कर्णमः प्रमुञ्चधनमनस्तु भयोरात्नियोर्जां याष्टदेहजवः पराता भगवोप अवदच्चस्तकं सहस्राक्षतेषधेन शीर्षल्याडामुखाशुवर्णस्मनाभवा विद्युन्द्रकवृद्धनविजोबाणवाग्मुद अनेशनस्तेषव आभरसङ्गधेयाते हेतिर्मेषुट्टमहस्ते बभवते धनहोदयास्मा विश्वतस्त्वयक्ष्मया प्रद्भुजारपस्ते अस्त्वायुधायाना तथा धृष्टवे उभाभ्यां ते नमः बाहुभ्यां दवधन्पने परिते धन्वनो हेदरस्मान् रक्तविश्वतः धोजषस्तवारे अस्मन्निधे हितं नमस्तेस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरां दगाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः सेनान्यदिशाञ्चपतेरपाडवा वृक्षेभ्यो हरिकेशेभ्यः पशूनां नमो नमः सस्पिञ्जरादिविषयपदेवधेनां नमो नमः बभ्रुषाय व्याधनेन्नानां पते नमो नमो हरिकेशाय उपविदने पुष्टानां पते नमो नमः भवस्य हेत्यै नमो नमः रुद्राय तथा विरेक्षेत्राणां पते नमो नमः सूताय हञ्जवनानां पते नमो नमो रोहितास्पते वृक्षाणां पते नमो नमः मन्त्रिणेवाञ्जक्षाणां पते नमो नमः भुवन्ते वार्वस्कृता उषधेनां पते नमो नमः उच्चैर्घोषाय क्रन्दे देवत्यूनां पते नमो नमः कृत्स्नवीताय धावते सत्वनां पतये नमः नमस्सः मानाय व्याधनेनां पतये नमो नमः ककुभारिशङ्गिने स्तेनानां पतये नमो नमो शङ्गिनिस्कराणां पतये नमो नमः प्रवञ्चते स्थायूनां पतये नमो नमो चरवे प्रचरायारण्यानां पतये नमो नमः सुरकाविद्भ्यो जघागं तद्भ्यो मुष्टतां पतये नमो नमः सुभ्यनक्तं चरभ्य प्रकृन्तानां पतये नमो नमो उष्णेशने गिरिजराय कुलुञ्चानां मेषवद्भ्यो तन्वाविद्भ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः ऐच्छद्भ्यो दृद्भ्यश्च वो नमो नमः सिभ्योभ्यद्भ्यश्च वो नमो नमः आसेनेभ्यश्यानेभ्यश्च वो नमो नमः सुपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः शुभापतिभ्यश्च वो नमो नमः श्वेभ्योश्च वो नमः नमः व्याधनेभ्यो विद्युन्देभ्यश्च वो नमो नमः अगणाभ्यश्च वृत्सपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यः गणपतिभ्यश्च वो नमो नमः विरूपेभ्यः विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमः रथिभ्यः रथेभ्यश्च वो नमो नमः रथेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्चेनादिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तिक्षद्भ्यः अर्धकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च नमामः पुण्यष्टेभ्यो निषादेभ्यश्च वो नमो नमः शकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमः मृगजभ्यश्वनिभ्यश्च वो नमो नमश्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च गण्ठाय च नमः कपर्दिने च व्यप्तकेशाय च नमः सहस्राक्षाय शतधन्वने च नमः गिरीशाय च विष्टाय च नमः महिष्टमाय शेषपदे च नमः ह्रस्वाय च वामनाय च नमः बृहदे च वृषीयसे च नमः वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जराय च नमः शीघ्राय च शेभ्याय च नमः ऊर्म्याय च वस्पन्याय च नमः स्रोतस्याय च द्वेप्याय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरजाय च नमः मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुध्नयाय च नमः सौभ्याय च प्रतिशर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमः पुण्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च जुरधाय च नमः शूराय च अभिन्धते च नमः वरपणे च वरोधने च नमः बिलविने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमः तन्दुभ्याय च हण्याय च नमः धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो शङ्गिने च षमते च नमस्तेक्ष्णे च वेचायुधने च नमः स्वायुधाय च धन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नेप्याय च नमः सोद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमः वृष्याय च वृष्याय च नमो मेघ्याय च विद्युत्याय च नमः ऐध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमः वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमः अग्रे वदाय च दूरे वदाय च नमः हन्त्रे च हनीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च पयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमस्तीर्थ्याय च कूल्याय च
नमः पार्याय च भार्याय नमः प्रतरणाय च उत्तरणाय नमः आधार्याय च लाद्याय नमः शिष्प्याय भेन्याय नमः जगत्याय च प्रभाह्याय नमः हिरण्याय प्रवत्याय नमः कुंजराय च क्षेराय नमः कवर्धनाय च पुलस्तये नमः गोष्ठ्याय च गृह्याय नमः स्तल्प्याय च गेह्याय नमः काट्याय च गह्वरेष्ठाय नमः हृदयाय च वेष्प्याय च नमः पाकं सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमः लोप्याय च लोप्याय च नमः ऊर्म्याय च वस्पन्याय च नमः स्रोतस्याय च द्वीप्याय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वाभिघ्नते च नमः आख्येते च प्रख्येते च नमः वक्रिकेभ्यो देवानागं हृदयेभ्यो नमः विक्षीणकेभ्यो नमः वज्रंवत्केभ्यो नमः आदिर्हदेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धस्पते दरिद्रनीरलोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनामवधो या ते रुद्रशिवाधनो शिवा विश्वाः भेषजे शिवा रुद्रस्य भेषजे तया नोमृजीवसे इमागं रुद्रादवसे कवर्धने क्षयद्वीराजप्रभराभे वदं यथा ऋषभसद्यपते जोष्पदे विश्वं पुष्टङ्ग्रामे अस्मिन् अनादरं मृडारो रुद्रोदरो वैस्कृतक्षयद्वीराय नमसा विधेपते छञ्चयोश्चमनराजय पिता तदस्यापतवरुद्रप्रणीतो मानो भखान्तवदमानोर्भगं मानोक्षन्तवदमानवक्षितं मानो बधे पितरमोदमातरं प्रियापानस्तनवो रुद्ररेरिणः मानस्तोकेतन ये मान आयुषमानो गोषुमानो अश्वेशरीरिणः वीरान् मानो रुद्रभापितो बधेरविष्पन्दो नमसा विधेपते आराध्य गोघ्नोदपूरुषघ्ने क्षेद्वीराजं नमस्मेते स्तो रक्षाजनोऽधिदेव ब्रोह्यथा जन शर्म यच्छा विवरः स्तुहे श्रुतङ्गर्तसञ्जीवानं मृगन्नभेमपहत्नमुग्रो मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन्निव पन्थुसेनाः परिडा रुद्रस्य हेतरवणक्तपरिद्वेषस्य द्रवद्रघायोः अवस्थिरा पखवद्भ्यस्तुनश्वपेढ्भस्तोगायतनयाय मृडया मीषुष्टपशुपतमशुभोरस्वना भव परमे वृक्ष आयुधं निधाय कृत्यं वसानाद्रविणाकं बिभ्रदागेः विकृतविलोहितनमस्तेऽस्तु भगवः यास्ते सहस्रं हेतयोन्यमस्मिन्निव पन्थुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशाना भगवः पुराचीडामुखाकृते सहस्राणि सहस्रशो ये रुद्रादभूम्यां तेषाकं सहस्रयोजने वसन्पादन्मसे अस्मिन् महच्चर्णवेऽन्तरिक्षे भवाधि नीलग्रीवाशतकण्ठाः सर्वाधाक्षमातराः नीलग्रीवाशतकण्ठादिवकं रुद्रोपश्यताः ये वृक्षेषु सस्पञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो जघासक्कवर्धिनः ये अन्येषु पात्रेषु ये पथां पथिर्क्षैलवृता विधः ये तीर्थानि प्रजनन्ति शृगावन्तोनशङ्गिरः य एतापन्तश्च भूयाकं षष्ठदशो रुद्रावतस्थिरे तेषाकं सहस्रयोजने वसन्पादन्मसे नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिव्येषावन्नं पात वरषविडपस्तेभ्यो दशप्राजेर्दशदक्षिणा दशप्रतेजेर्दशोते जेर्दशोर्ध्वास्तेभ्यो नमस्ते नामृडयन्ततेन्द्विष्मो यश्च लोद्वेष्टितं भोजं भेदधामि त्र्यम्बकं यजामहे सुगन्धं पुष्टिवर्धनं उर्वारुकबन्धनान् मृत्योर्वृक्षेवामृतात् यो रुद्रो अग्नं यो अप्सु य ओषधेषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमहितं भाषा मृत्योभर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वेदामहे मृत्युभे स्वाहा प्राणानां ग्रन्थिरुद्रो माभिशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युं मे पाहि सदा शिवो ओम ओर्क्षपे सोनृताचपे पयश्चपे रसश्चपे घृतञ्चपे मधुचपे सग्धश्चपे सपेतश्चपे कृषश्चपे वृष्टिश्चपे जैत्रञ्चप औद्भिद्यञ्चमे रयश्चपे राजश्चपे पुष्टञ्चपे पुष्टिश्चपे विभुचपे प्रभुचपे बहुचपे भूयश्चपे पूर्णञ्चपे पूर्णतरञ्चपे क्षतिश्चपे कूयवाश्चपे नञ्चपे क्षुच्चपे व्रीहयश्चपे यवाश्चपे माशाश्चपे तिलाश्चपे मुद्गाश्चपे खल्वाश्चपे गोधूमाश्चपे मसुराश्चपे प्रियङ्गवश्चपे नवश्चपे श्यामागाश्चपे निवाराश्चपे अश्माचमे हर नमः पार्वतीपतये हर हर महादेव हर